ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योमुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योमुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योमुक्षीयमामृतात् स्वाहा। ॐ मृत्युञ्जय महादेवाः त्राहि मां शरणागताः जन्म मृत्युर्जरा व्याधि संसार भयनाशनम् स्वाहा। ॐ मृत्युञ्जय महादेवा त्राहि मां शरणागताः जन्म मृत्युर्जरा व्याधि संसार भयनाशनम् स्वाहा।